ॐ गङ्गणपतये नमः श्रीगणेशस्तुती नमस्ते विघ्ननाशाय भक्तानां हितकारक नमस्ते विघ्नकर्त्रे वै ह्यभक्तानां विनायक नमो मूषकवाहाय गजवक्त्राय धीमते आदिमध्यन्तहीनायादिमध्यन्तस्वरूपिणे चतुर्भुजधरायैव चतुर्वर्गप्रदायिने एकदन्ताय वैतुभ्यम् हे रं बाय नमो नमः लम्बोदराय देवाय गजकर्णायढुण्ढये योगशान्तिस्वरूपाय योगशान्तिप्रदायिने योगिभ्यो योगदात्रे च योगिनां पतये नमः चराचरमयायैव प्रणवाकृतिधारिणे सिद्धिबुद्धिमयायैव सिद्धिबुद्धिप्रदायक सिद्धिबुद्धिपते तुभ्यं नमो भक्तप्रियाय च अनन्ताननदेवेश प्रसीद करुणानिधे दासोऽहं ते गणाध्यक्ष मां पालय विशेषतः धन्योऽहं सर्वदेवेषु दृष्ट्वा पादं विनायक कृतकृत्य महायोगी ब्रह्मभूतो न संशयः यद्य प्रसन्नभावेन वरदोषी गजानन तदा मां शापहीनं त्वं कुरु देवेन्द्रसत्तमम् तव भक्तिलुडां येहि यया मोहो विनश्यति तव भक्ते स वासो ममास्तु गणनायक यदा सङ्कटसंयुक्तस्तदा स्मरनतस्तव निसङ्कटोऽहमत्यन्त भवामि त्वत्प्रसादकः एव मुक्त्वा प्रणतो भक्तिसंयुता अमुवाच गणाध्यक्षो भक्तवत्सलभावता